अथ षष्ठमोऽध्यायः। श्रीभगवानुवाच अनाश्रितकर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्चाक्रियः। यं सन्न्यासमिति प्राहुर्योगं तं विद्धि पाण्डव न हि सन्न्यस्तसंकल्पो योगी भवति कश्चन। आरुरुक्षो मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते। यथा हीन इन्द्रियार्थेषु न कर्मष्वनुषज्यते सर्वसंकल्पसन्न्यासी योगारूढस्तदोच्यते। उद्धारेतात्मनात्मनं न आत्मनम् अवसादयेत् आत्मैव हि आत्मनो बन्धुरात्मैव रिपु आत्मना बन्धुरात्मा मनस्तस्य येनात्मैवात्मनो जिता अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्ण सुखदुःखेषु तथा मानपमानयो ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रिया युक्त इति उच्यते योगी समलोष्टकाञ्चन। सुहृतं मित्र हरि उदासीन मध्यस्थद्वेषु बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जीत सतात्मानं रहसि स्थितः एकाकी यतचित्तात्मा निराशीरपरिग्रहः शुचो देशे प्रतिष्ठाप्य स्थिरमासनम् आत्मना न त्युच्छ्रितं न नीचं चैलाजीन कुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यत्तचित्तेन्द्रियक्रिया उपविशने युज्योग्मात्मविशुद्धये समकायशिरो ग्रीव धारयन् अचलं स्थिर सम्प्रेक्ष्य नासिकाग्रं स्वं दिशाश्च अवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनः संयम्यमच्चित्तो युक्त आसीत् मत्परः युञ्जानैव सदात्मानं योगी नियतमानसा शान्ति निर्वाण परमा मत्सस्ताम् अधिगच्छति नातिश्रस्तस्तु योगोऽस्ति न चैकान्तं मनश्नता न चाति स्वप्नशीलस्य जागतो नैव चार्जुन युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इति उच्यते तदा यथा दीपो निवातस्थो नेङ्गते सोपमो स्मृता योगिनो यतचित्तस्य युञ्जतो योगम् आत्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मनं प्रसन्नात्मनि तुष्यति सुखम् आत्यन्तिकं यत्तद्बुद्धिराग्रहम् अति इन्द्रियम् वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वता यं लब्ध्वा चापरं लाभं मन्यते नाधिकं तथा यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग वियोगं योगसन्निधम् स निश्चयेन योक्तव्यो योगो निर्विण्ण चेतसा संकल्प प्रभवान् कामान् त्यक्ता सर्वान् शेषता मनसैवेन्द्रियग्रामं विनियम्य समन्ततः
शनैः शनैरुपरमेत बुद्ध्या धृति गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चलति मनश्चञ्चलम् अस्थिरं ततोस्ततो नियम्येत उदात्म्यन्नेव वशं नयेत् प्रशान्त मनसं येन योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतं कल्मषम् युञ्जनैव सदात्मानं योगी वियतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थ आत्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वम् अस्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोप्यमेन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मता अर्जुन उवाच योऽयं योगस्त्वया प्रोक्त साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वस्थितिं स्थिराम् चञ्चलं हि मनः कृष्ण प्रणाति बलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवान् उवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मना योगो दुष्पाप इति मे मतिः वशात्मना तु यतता शक्यो वाप्तुं पायत अर्जुन उवाच अयाति श्रद्धयोपेते योगश्चलितमानसः अप्राप्य योगसंसिद्धि कां गति कृष्ण गच्छति कश्चिनोऽप्य विभ्रष्टस्य छिन्नभ्रमिव नश्यति अप्रतिष्ठो महाभावो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण छेत्तुम् अर्हस्य शेषतः त्वदन्यः संशयस्य छेत्ता न उपपद्यते श्रीभगवान् उवाच पार्थं नैव नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतं लोकान् वर्षित्वा शाश्वती समा शुचीनां श्रीहतां गेहे योगो भ्रष्ट विजायते अथ योगेनामेव कुले भवति धीमताम् एतद्वि दुर्लभतरं लोके जन्म यदि दुदृशा तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूय संसिद्धो कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते यवशोऽपि स जिज्ञासुरपि योगस्य शब्दब्रह्मति वर्तते प्रयतात्मनस्तस्तु योगी संशुद्ध किल्बिषम् अनेकजन्म संसिद्धस्ततो यति परां गतिम् तपस्विभ्यो अधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिष्यश्चाधिको योगी तस्मात् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेऽन्तरात्मना श्रद्धावान् भजते यो मां समे युक्तः तमो मतः।